ओम श्री गणेशाय नमः। अथ श्री गणेश कवचम ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्तांगरागं विभों तुर्ये तु द्विभुजं सितांगरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यत्तोष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबीर्यां निधिपः पायां दीशान्यामीशनन्दनः दिव्याव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गवाश्वं विकटोवतु पूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्ध्यं चमोचयेत्
राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत्। इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये। मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचिद्। राक्षसासुरवेताल दैत्यदानवसम्भवा ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम्। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभोम्। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः। नयने भालचन्द्रस्तु गजास्यत्तोष्ठपल्लवौ। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः। दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः। कौबीर्यां निधिपः पायां ईशान्यामीशनन्दनः। दिव्याव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं। राक्षसासुरवेताल ग्रहभूत पिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं। वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा। कपिलो जाविकं पातु गवाश्वं विकटोऽवतु। पूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु
वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्ध्यं वचमोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचिद् राक्षसासुरवेताल दैत्यदानवसम्भवा ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यत्वोत्ष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिंगं गुह्यं सदा पातु वक्रतुंडो महाबलः गणक्रीडो जानुजंघे ऊरो मंगलमूर्तिमान् एकदंतो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अंगुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वांगानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोवतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबीर्यां निधिपः पायां दीशान्यामीशनन्दनः दिव्याव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेताल ग्रहभूत पिशाचतः
पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गवाश्वं विकटोवतु पूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्ध्यं वचमोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यत्वोत्ष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिंगं गुह्यं सदा पातु वक्रतुंडो महाबलः गणक्रीडो जानुजंघे ऊरो मंगलमूर्तिमान् एकदंतो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अंगुलिश्च नखान् पातु पद्महस्तो रिनाशनः सर्वांगानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं
धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबीर्यां निधिपः पाया ईशान्यामीशनन्दनः दिव्याव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गवाश्वं विकटोऽवतु पूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्ध्यं वचमोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचिद् राक्षसासुरवेताल दैत्यदानवसम्भवा ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ययुगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यत्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान्
धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिंगं गुह्यं सदा पातु वक्रतुंडो महाबलः गणक्रीडो जानुजंघे ऊरो मंगलमूर्तिमान् एकदंतो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अंगुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वांगानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोवतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्यात् वायव्यां गजकर्णकः कौबीर्यां निधिपः पायां दीशान्यामीशनन्दनः दिव्याव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गवाश्वं विकटोवतु पूर्जपत्रे लिखित्वेदं यः कंठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्ध्यं वचमोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचिद् राक्षसासुरवेताल दैत्यदानवसंभवा ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्तांगरागं विभों तुर्ये तु द्विभुजं सितांगरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः
ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यत्वोत्ष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः कौबीर्यां निधिपः पाया दीशान्यामीशनन्दनः दिव्याव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गवाश्वं विकटोवतु पूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस् स्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्ध्यं वचमोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित्
राक्षसासुरवेताल दैत्यदानवसम्भवा ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यत्वोत्ष्टपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिंगं गुह्यं सदा पातु वक्रतुंडो महाबलः गणक्रीडो जानुजंघे ऊरो मंगलमूर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अंगुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वांगानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोवतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्यात् वायव्यां गजकर्णकः कौबीर्यां निधिपः पायां दीशान्यामीशनन्दनः दिव्याव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गवाश्वं विकटोवतु पूर्जपत्रे लिखित्वेदं यः कंठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्ष्यः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस् स्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्ध्यं चमोचयेत् राजदर्शनवेलायां
पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत्। इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये। मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं। सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचिद्। राक्षसासुरवेताल दैत्यदानवसम्भवा ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम्। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः। नयने भालचन्द्रस्तु गजास्यत्तोष्ठपल्लवौ। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गणक्रीडो जानुजङ्घे ऊरो मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः। दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्याद् वायव्यां गजकर्णकः। कौबीर्यां निधिपः पायादीशान्यामीशनन्दनः। दिव्याव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं। राक्षसासुरवेताल ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वं तमः स्मृतिं। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं। वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा। कपिलो जाविकं पातु गवाश्वं विकटोऽवतु। पूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्।
यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्ध्यं वचमोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचिद् राक्षसासुरवेतालं दैत्यदानवसम्भवा ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायान्तु मयूरवाहनमिमं षड्बाहुकं सिद्धिदम् द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभों तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकः शिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं काश्यपः पातु भ्रूयुगन्तो महोदरः नयने भालचन्द्रस्तु गजास्यत्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्धः स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वे पृष्ठं विघ्नहरः शुभः लिंगं गुह्यं सदा पातु वक्रतुंडो महाबलः गणक्रीडो जानुजंघे ऊरो मंगलमूर्तिमान् एकदंतो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः अंगुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वांगानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूम्रकेतुः सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोवतु प्राच्यां रक्षतु बुद्धिश आग्नेय्यां सिद्धिदायकः दक्षिणस्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताव्यात् वायव्यां गजकर्णकः कौबीर्यां निधिपः पाया दीशान्यामीशनन्दनः दिव्याव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृतं राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु
रजः सत्त्वं तमः स्मृतिं ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं दयां कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जाविकं पातु गवाश्वं विकटोवतु पूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं प्राप्नुयात् ध्रुवं मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि सप्तवारं पठेद्यस्तु दिनानामेकविंशतिं तत फलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहे गतं सद्यो राज्ञा वन्ध्यं वचमोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिं च सभां जयेत् इदं गणेशकवचं मुद्गलेन समीरितं कश्यपाय च तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं सर्वरक्षाकरं सर्व मनः कामप्रपूरकम् अनेनास्य कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा।